श्री आंजन्य अष्टोत्तरशतनाम स्तोत्रम्। आंजन्यो महावीरो हनुमानामारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेदा सर्वमायाविभञ्जनः सर्वबन्धविमोमुक्ता च रक्षो विध्वंसकारकः परिविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परियन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेनसहाकृतः सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरप्रभो बलसिद्धिकरः सर्वविद्यासम्प्रतिपादकः कपीसेनायकश्च भविष्यचतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्यमान् सञ्चद्वालसन्नद्धारं पमानिष्घोज्ज्वलः गन्धर्वविद्याततो यज्ञो महाबलपराक्रमः काराग्रहमोक्ता च शङ्खलां बन्धमोचकः सागरोत्तारकप्राज्ञो रामदूता प्रतापवान् वानरः केसरीसूता सीताशोकनिवारकः अञ्जनागर्वसम्भूतो बलार्कचन्द्रशनाननः विभीषणाप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वृजिकायो महाद्युति चिरञ्जीवी रामभक्तो दैत्यकार्यविधायकः अक्षहन्ता कञ्चनाभः पञ्चवक्त्रो महातपः लङ्किणी भञ्जनी श्रीमान् सिंहिका प्राणभञ्जना गन्धमादन्यशोलस्थो लङ्कापुरीविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुराचितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वाटिनो नागपूजितः कबलीकृतमार्तण्ड मण्डलो विजतेन्द्रियः रामशुग्रीवसन्धाता महिरावणमर्दनः स्फटिकाभो वागदेशो नव्यकृतिमपण्डितः चतुर्बाहु दीनबन्धो महात्मा भक्तवत्सलः सञ्जीवनग्राहता शुचिवार्मीन्द्रव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रशान्तात्मा शतकण्ठमदापहत् योगी रामकथालोलः सीतान्वेषपण्डितः वृदंष्टो वज्रनखो हृदवीर्यसमुद्भवः इन्द्रजिद्वहितामोघः ब्रह्मशास्त्रविनिवारकः पार्थिध्वजाङ्ग्रसंवासी षड्पञ्जरभेदकः दक्षबाहुर्लोकपूज्यो जाम्बवप्रीतिवर्धनः सीतासमेत श्रीराम पादसेवाधुरन्धरः इत्येवं श्रीहनुमतो नामाष्टोत्तरशततमः यः पठे शृणुयात् नित्यं सर्वकामाप्नुवाप्नुयात् इति श्रीमद् आञ्जनेय अष्टोत्तरशतनाम स्तोत्रं सम्पूर्णम्।